नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। परिस्थितिसंरक्षणे हरितवल्करणे च प्रामुख्यं दत्त्वा सौदी अरेबिया राष्ट्रं लोकेषु मातृकारूपेण वर्तते। सौदी ग्रीन् इनिशियेटिव् इति पद्धतिम् अनुसृत्य सौदी राष्ट्रे 10 लक्षं हेक्टर् ऊषरभूमयः विकास्य 15.9 कोटि वृक्षाः आरोपितवन्तः च इति सौदी परिस्थितिमन्त्रालयः रियाद् नगरे समायोजिते समारोहे प्रास्तौत्। 2021 वर्षे मार्च् मासस्य 27 दिने प्रधानमन्त्रिणा श्रीमता सल्मान् राजकुमारेण आविष्कृतायां पद्धत्याम् आ राज्यं सहस्रकोटि वृक्षान् रोपयितुं तथा 400 लक्षं हेक्टर् भूमीनाम् उर्वरतां कर्तुं च निश्चिताय। एर्णाकुळम् आलप्पुळ तीरदेश रथ्यायाः द्विगुणीकरणप्रवर्तनपश्चात्तले तत्रस्थं 200 वर्षाणि यावत् पुरातनं सेण्ट् आण्टणीस् आराधना स्थलं नूतनसाङ्केतिकवैदग्ध्ये 25 मीटर् दूरे स्थापयति। एकवर्षात् पूर्वं रेल् यात्रा संघेन संलग्नम् इदं क्रैस्तवमन्दिरं स्खलयितुमेव रेल् संघः निश्चिताय। तथापि चरित्रस्मारकमिदं संरक्षणीयमिति जनानां चरित्रकाराणां निरन्तरनिवेदनात् परमेव मन्दिरमिमं पुनഃस्थापयितुम् अधिकारः रेल् संघः निश्चिताय। हरियाणा राज्यस्य कुरुक्षेत्र निर्माण संघः एव अस्य पुनःस्थापननिर्माणे उत्तरदायकः। उत्तराखण्ड राज्ये 50-600 वर्षाणि यावत् पुरातनं मन्दिरं पुनःस्थाप्य अनुभवपरिज्ञानं च श्रीराम संघस्य अस्ति। केवलं 4.5 रूप्यकेभ्यः एव पुनःस्थापनस्य नियोगं श्रीराम निर्माण संघः सम्पादयति स्म। धन्यवादः।